नमस्कार बंधुगण, आपण को आम चैनल को स्वागत। आज आम आपण को प्रभु श्री गणेशंकर एक शक्तिशाली मंत्र सुनाइबाकू जाउछु। एही गणपति मंत्र सुनिबा एवं जप करिबा द्वारा समस्त प्रकार अवरोध और विघ्न दूर हुए। मंत्रर प्रभाव रे मानसिक शांति मिलिथाए और एहा मनरु दुख और भय को हरण करिनिए। एही मंत्रर ध्वनि परिवेश को सकारात्मक ऊर्जा रे भरी दिए और जीवन रे सफलता आनिथाए। एही मंत्रर संपूर्ण 108 जप प्रतिदिन श्रवण करिबा द्वारा आपण एहार शुभ फल पाई परिबे। बंधुगण, मंत्र सुनिबा पूर्वरु आमर एही चैनल को सब्सक्राइब करी बेल आइकन को प्रेस करि दियंतु, जहा द्वारा आपण प्रतिदिन नुआ नुआ शक्तिशाली और दिव्य मंत्रर वीडियो पाई परिबे, जहा आपणंकु और आपणंक परिवार को नकारात्मक शक्ति गुड़िकरु रक्षा करी आपणंकु एक शांतिपूर्ण और सफल जीवन प्रदान करिबो। तेबे आसंतु सुनिबा एही अलौकिक मंत्र को। भिडियोटी भल लगिले लाइक करी कमेंट रे ओम गणपतये नमः लिखि दियंतु। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपतिर्हस्ते मुखो द्वादशारे यजेन्द्रणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपतिर्हस्ते मुखो द्वादशारे यजेन्द्रणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपतिर्हस्ते मुखो द्वादशारे यजेन्द्रणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपतिर्हस्ते मुखो द्वादशारे यजेन्द्रणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपतिर्हस्ते मुखो द्वादशारे यजेन्द्रणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपतिर्हस्ते मुखो द्वादशारे यजेन्द्रणम्।
गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः
नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो
धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो
मुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम्
गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम्
गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः
नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो
गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम्
गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः
नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो
दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो
गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम्
गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारी यजेन्द्रणम्